नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमस्ताराय ताराय नमः। नमः शम्भवे शम्भवे च शम्भव इति शम्भवे च मयो भवे मयो भवे च मयो भव इति मयः भवे च नमः। नमः शङ्कराय शङ्कराय च शङ्करायेति शङ्कराय च मयस्कराय मयस्कराय च मयस्करायेति मयः कराय च नमः। नमः शिवाय शिवाय च शिवतराय शिवतराय च शिवतरायेति शिवतराय। ॐ नमस्ताराय ताराय नमो नमस्ताराय ताराय नमो नमस्ताराय ताराय नमः। नमः शम्भवे शम्भवे नमो नमः शम्भवे शम्भवे च शम्भवे शम्भवे च शम्भव इति शम्भवे च मयो भवे मयो भवे च मयो भवे मयो भवे च मयो भवे मयो भवे च मयो भव इति मयः भवे च नमो नमश्च नमः। नमः शङ्कराय शङ्कराय नमो नमः शङ्कराय शङ्कराय च शङ्कराय शङ्कराय च शङ्करायेति शङ्कराय च मयस्कराय मयस्कराय च मयस्कराय मयस्कराय च मयस्कराय मयस्कराय च मयस्करायेति मयः कराय च नमो नमश्च नमः। नमः शिवाय शिवाय नमो नमः शिवाय शिवाय च शिवाय शिवाय च शिवतराय शिवतराय च शिवतराय शिवतराय च शिवतराय शिवतराय च शिवतरायेति शिवतराय। ॐ नमस्ताराय ताराय नमो नमस्ताराय नमो नमस्ताराय नमो नमस्ताराय नमः। ताराय नमो नमस्ताराय ताराय नमः शम्भवे शम्भवे नमस्ताराय ताराय नमः शम्भवे
नमः शम्भवे शम्भवे नमो नमः शम्भवे च शम्भवे नमो नमः शम्भवे च शम्भवे च शम्भवे शम्भवे च मयो भवे च शम्भवे शम्भवे च मयो भवे शम्भव इति शम्भवे च मयो भवे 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 च नमो नमश्च मयो भवे च नमः मयो भव इति मयः भवे च नमो नमश्च नमः शङ्कराय शङ्कराय नमश्च नमः शङ्कराय नमः शङ्कराय शङ्कराय नमो नमः शङ्कराय च शङ्कराय नमो नमः शङ्कराय च शङ्कराय च शङ्कराय शङ्कराय च मयस्कराय च शङ्कराय शङ्कराय च मयस्कराय शङ्करायेति शङ्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च नमो नमश्च मयस्कराय च नमः मयस्करायेति मयः कराय च नमो नमश्च नमः शिवाय नमश्च नमः शिवाय शिवाय नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय च शिवाय च शिवतराय च शिवाय च शिवतराय च शिवतराय च शिवतराय च शिवतराय च शिवतराय च शिवतराय च शिवतरायेति शिवतराय